वास्तोष्पते विश्वरूपाण्या विसन् सुखा सुसेवये दिना यदर्जुनसारमेयदत पिशङ्गयच्छ सेवे ब्रभ्राजन्त ऋषयवुपस्रक्वेषु बप्सतो निशस्वपा स्तेनाम् रायसारमेय तस्करं वा पुनः सरस्तोतृ निद्रं शरायसकि रायस दुश्चुनायसे निशस्वपा त्वं सूकरस्य दर्धर्तु निन्द्रस्य रायसि किमस्मान्दुश्चु नायसी निशस्वपा सस्तु माता सस्तु पिता सस्तु श्वासस्तु विश्वतिः स्वस्तन्तु सर्वे ज्ञातय स्वप्नयमभितो जनः य आस्ते यश्च चरति यश्च पश्यति नोकनः तेषां संहन्मो अक्षाणि यधेदं हर्म्यं तथा सहस्रशृङ्गो वृषभो यस्य मुद्रा ध्रुवाचरत् तेना सहस्येनावयम् निजनान् स्वापयामसि प्रोष्टेशया वह्येशया नारीर्यास्तल्पसी वरी स्त्रियो या पुण्यगन्धास्ता सर्वा स्वापयामसि स्वप्नस्वप्नाधिकरणे सर्वं निष्वापया पुनः आसूर्यमान्यान् स्वापया अजगरो नाम सर्प सर्पिरपि शो महान् तस्मिन् हि सर्पसुधता तेन त्वा स्वापयामसि सर्पः सर्पो अजगरा सर्पिरपि महान् तस्य सर्पात् सिन्धवस्तस्य गामसीमही कालिको नाम सर्पो नवनागसहस्रबलः यमुना ह्रदो हसो जातो ये नारायणवाहना यदि कालिकदूतस्य यदि काकालिकाद्भयात् जन्मभूमिमतिक्रान्तो निर्विशो याति कालिकः तेभिर्यज्ञमिमं नो भागधेयं जुषस्व तृप्तां जुहर्मातुलस्येव योषाभागस्ते पैतृष्वसेया वपामि यशस्करं बलवन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश्वपतिर्नराणम् सुमाङ्गल्यसततं दीर्घमायुः कर्कोटकनामसर्पो यो विषवुच्यते। तस्य सर्पस्य सर्वत्वं तस्मै सर्प नमोस्तु ते नमोऽस्तु सर्पेभ्यो एक च पृथिवीमनु येऽन्तरिक्षे यदि सर्पेभ्यो तेभ्यः सर्पेभ्योन्नमः या ईषवो यातुधानानां ये वा वा वटेषु शरते तेभ्य ये वाधो रोचने दिवो ये वा सूर्यस्य रश्मिषु ये चाप्यप्सु सदकृतं तेभ्यः नमः नर्मदायै नमः प्रातर्नर्मदायै नमो निसी नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विष सर्पापसर्प भद्रन्ते दूरं गच्छ महायशः जनमे जयया गान्ति आस्तीकवचनं स्मरन् आस्तिकवचनां श्रुत्वा यः सर्पो न निवर्तते स तदा विद्यते मूर्ध्ना गिरिर्वज्रहतो यथा अगस्त्यं माधवं चैव मुचिकुन्दं महामुनिं स्वपल्गमास्तिकं चैव पञ्चैतानि स्मरेन्निसि जरत्कारो जलत्कारो आस्तीकपन्नमे भजा माम पन्नगेभ्यो पन्नगेभ्योभिरक्षन्त्यो न म इति अमिवः वास्तोष्पते विश्वरूपाण्या विसन् सुखासुसेवये दिना यदर्जुनसारमेयदत पिशङ्गयच्च सेवे ब्रभ्राजन्त ऋषयवुपस्रक्वेषु बप्सतो निशस्वपा स्तेनाम् रायसारमेय तस्करं वा पुनः सरस्तोतृ निद्रं शरायसकि रायस किमस्मान्दुश्चुनायसी निशस्वपा त्वं सूकरस्य दर्धर्तु सूकरस्तोतृनिन्द्रस्य रायसि किमस्मान्दुश्चुनायसी निशस्वपा सस्तु माता सस्तु पिता सस्तु श्वासस्तु विश्वतिः स्वस्तन्तु सर्वे ज्ञातय स्वप्नयमभितो जनः य आस्ते यश्च चरति यश्च पश्यति नो कनः तेषां संहन्मो अक्षाणि यधेदं हर्म्यं तथा सहस्रशृङ्गो वृषभो यस्य मुद्रा ध्रुवाचरत् तेना सहस्येनावयम् निजानान् स्वापयामसि प्रोष्टेशया वह्येशया नारीर्यास्तल्पसी वरी या पुण्यगन्धास्ता सर्वा स्वप्नस्वप्नाधिकरणे सर्वं निष्वापया पुनः आसूर्यमान्यान् स्वापया दूषिजाग्रियदहिम् अजगरो नाम सर्प तस्मिन् हि सर्पसुधता तेन त्वा स्वापयामसि सर्पः सर्पो अजगरा सर्पिरपि महान् तस्य सर्पात् सिन्धवस्तस्य मही कालिको नाम सर्पो नवनागसहस्रबलः यमुना ह्रदो हसो जातो ये नारायणवाहना यदि कालिकदूतस्य यदि काकालिकाद्भयात् जन्मभूमिमतिक्रान्तो निर्विशो याति आयाहीन्द्रपतिभिरीति तेभिर्यज्ञमिमं नो भागधेयं जुषस्व तृप्तां जुहर्मातुलस्येव योषाभागस्ते पैतृष्वसेया वपामि यशस्करं बलवन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश्वपतिर्नराणम् सुमाङ्गल्यसततं दीर्घमायुः सर्पो यो दृष्टिविषमुच्यते तस्य सर्पस्य सर्वत्वं तस्मै सर्पनमोस्तु ते नमोऽस्तु सर्पेभ्यो एक च पृथिवीमनु येऽन्तरिक्षे यदि ये ते सर्पेभ्यो तेभ्य सर्पेभ्योन्नमः या ईषवो यातु धानानां ये वा वा वटेषु ते शरते तेभ्य सर्पेभ्यो नमः ये वाधो रोचने दिवो ये वा सूर्यस्य रश्मिषु ये चाप्यप्सु सदकृतं तेभ्यः नमः नर्मदायै नमः प्रातर्नर्मदायै नमो निशी नमोस्तु नर्मदे तुभ्यम् त्राहि मां विष सर्पधम् सर्पा दूरं गच्छ महायशः जनमे जयया गान्ति स्मरन् आस्तिकवचनां श्रुत्वा यः सर्पो न निवर्तते स तदा विद्यते मूर्ध्ना गिरिर्वज्रहतो यथा अगस्त्यं माधवं चैव मुचिकुन्दं महामुनिं स्वपल्गमास्तिकं चैव पञ्चैतानि स्मरेन्निसि जरत्कारो जलत्कारो आस्तीकपन्नमे भजा मां पन्नगेभ्यो पन्नगेभ्योऽभिरक्षन्त्यो न म इति ः वास्तोष्पते विश्वरूपाण्या विसन् सुखासुसेवये दिना यदर्जुनसारमेयदत पिशङ्गयच्छ सेवे ब्रभ्राजन्त ऋषयवुपस्रग्वेषु बप्सतो निशस्वपा स्तेनाम् रायसारमेय तस्करं वा पुनः सरस्तोतृ निद्रं शरायसकि रायस किमस्मान्दुश्चुनायसे निशस्वपा त्वं सूकरस्य दर्धर्तु सूकरस्तोतृनिन्द्रस्य रायसि किमस्मान्दुश्चुनायसी निशस्वपा सस्तु माता सस्तु पिता सस्तु श्वासस्तु विश्वतिः स्वस्तन्तु सर्वे ज्ञातय स्वप्नयमभितो जनः य आस्ते यश्च चरति यश्च पश्यति नोकनः तेषां संहन्मो अक्षाणि यधेदं हर्म्यं तथा सहस्रशृङ्गो वृषभो यस्य मुद्रा ध्रुवाचरत् तेना सहस्येना वयं निजानान् स्वापयामसि प्रोष्ठेशया वह्येशया नारीर्यास्तल्पसी स्त्रियो पुण्यगन्धास्ता सर्वा स्वापयामसि स्वप्नस्वप्नाधिकरणे सर्वं निष्वापया पुनः आसूर्यमान्यान् स्वापया दूषिजाग्रियदहिं अजगरो नाम सर्प तस्मिन् हि सर्पसुधता तेन त्वा स्वापयामसि सर्पः सर्पो अजगरा महान् तस्य सर्पात् सिन्धवस्तस्य गामसीमही कालिको नाम सर्पो नवनागसहस्रबलः यमुना ह्रदो हसो जातो ये नारायणवाहना यदि कालिकदूतस्य यदि काकालिकाद्भयात् जन्मभूमिमतिक्रान्तो निर्विशो आयाहीन्द्रपतिभिरीति तेभिर्यज्ञमिमं नो भागधेयं जुषस्व तृप्तां जुहर्मातुलस्येव योषाभागस्ते पैतृष्वसेया वपामि यशस्करं बलवन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश्वपतिर्नराणम् सुमाङ्गल्यसततं दीर्घमायुः सर्पो यो दृष्टिविषमुच्यते तस्य सर्पस्य सर्वत्वं तस्मै सर्प नमोस्तु ते नमोऽस्तु सर्पेभ्यो एक च मनु येऽन्तरिक्षे यदि ये ते सर्पेभ्यो तेभ्यः सर्पेभ्योन्नमः या ईषवो यातुधानानां ये वा वनस्पतीङ्गे वा वटेषु ते शरते तेभ्य सर्पेभ्यो नमः ये वाधो रोचने दिवो ये वा सूर्यस्य रश्मिषु ये चाप्यप्सु सदकृतं तेभ्यः सर्पेभ्योन्नमः नर्मदायै नमः प्रातर्नर्मदायै नमो निशी नमोस्तु नर्मदे तुभ्यं त्राहि मां विष सर्पधम् सर्पा दूरं गच्छ महायशः जनमे जयया गान्ति स्मरन् आस्तीकवचनां आस्तीक श्रुत्वा यः सर्पो न निवर्तते स तदा विद्यते मूर्ध्ना गिरिर्वज्रहतो यथा अगस्त्यं माधवं चैव मुचिकुन्दं महामुनिं स्वपल्गमास्तिकं पञ्चैतानि स्मरेन्निसि जरत्कारो जलत्कारो आस्तीकपन्नमे भजा आस्तीकसत्यसन्धु मां पन्नगेभ्योऽभिरक्षतु पन्नगेभ्योभिरक्षन्तु न